उपाधिक्षदाक्षन्तव चरणनामा गुरुरसौ मरालानां शङ्के मसृणगतिलालित्यशरणौ अतस्ते निस्तन्त्रं नियतममुना सख्यपदवीं प्रसन्नं पाथोजं प्रतिदधति कामाक्षिकुतुकं दधानैः संसर्गं प्रकृतिमलिनैषट् पदकुर्विजाधीशाघ विधिषु विदर्भर्मुकुता रजो मिश्री पद्मतमी काम पदरोधस्ते युक्तो विषमशरवर प्रियतमे कवित्वश्रीमिश्रीकरणनिपुणौ रक्षणचणौ विपन्नानां श्रीमन्नलिनमशृणौ शोणकिरणौ मुनीन्द्राणां मन्तःकरणशरणौ मन्दशरणौ मनोग्नौ कामाक्ष दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्वादपि स परयोर्मुक्ति करयोर्नकश्रीर् कलितुलयोस्ताम्रतलयोः निलीये कामाक्षा निगमनुतयोर्नाकिनतयोर्निरस्तप्रोन्मीलन् नलिनमदयोरेव पदयोः स्वभावादन्योन्यं किसलयमपीदं तव पदं रीम्ना शोणिम्ना भगवति दधाते ते वने पूर्वस्य से सततम वने किं तो जगता परेत स्फुति हृदय वाचालोपि प्रकटमणिमञ्जीरनि न दै स दैवानन्दार्ध्वान् विरचयति वाचञ प्रकृत्या तेषो न च विरपि च कामाक्षिचरण मनीषानैर्मल्यं कथमिव नृणां मां सलयते चलतृष्णावीचि परिचलनपर्याकुलतया मुहुर्भ्रान्त्वा तान्तः परमशिव वामाक्षि परवान् तितीर्षुः ती कामाक्षि प्रचुरतरकरुमा बुधिम कथाहं लप्स्येत चरणमणिषेतुं गिरिसुते विशुष्यन्त्याम प्रज्ञा सरिति दुरित ग्रीष्म समय प्रभावेण क्षीणे सति मम मा मनह मा केकिनिसुचा त्वदीयः कामाक्षी स्फुरितचरणाम्बोधमहिमा नभोमा साटोपं नगपतिसुते किं न कुरुते विनम्राणां चेतो भवनवलभीसीम्निचरणप्रदीपे प्राकाश्यं ददति तव निर्धूततमसी असीमा कामाक्षी स्वयमलघु दुष्कर्मलहरि विघुर्णती शां सलभपरीपाटी वजते विराज शुक्तिर्न खिण मुक्तापत्थो रास धरिरपि नराणां प्रणमतां त्वदीयः कामाक्षि ध्रुवमलघुवह्निर्भवनि मुनिनाज्ञानाग्नेररणिरयमङ्ग्रेर्विजयते